श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 69तमः सर्गः लवणवधः। तच्छ्रुत्वा भाषितं तस्य शत्रुघ्नस्य महात्मनः क्रोधमाहारयत् तीव्रं तिष्ठ तिष्ठेति चाब्रवीत्। पाणौ पाणिं विनिष्पिष्य दन्तान् कटकटाप्य च लवणो रघुशार्दूलम् आह्वयामास चासकृत्। तमाह्वयन्तं सौमित्रिः लवणं घोरदर्शनं शत्रुघ्नो देवशत्रुघ्नः इदं वचनमब्रवीत्। न शत्रुघ्नः तथा जातः यथान्ये निर्जितास्त्वया तदद्य बाणाभिहतः व्रज त्वं यमसादनम्। ऋषयोऽप्यद्य पापात्मन् मया त्वां निहतं रणे पश्यन्तु विप्रा विद्वांसः त्रिदशा इव रावणम्। त्वयि मद्बाणनिर्दग्धे पतितेऽद्य निशाचर पुरे जनपदे चापि क्षेममेव भविष्यति। अद्य मद्बाहुनिष्क्रान्तः शरो वज्रनिभाननः प्रवेक्ष्यते ते हृदयं पद्मम् अंशुरिवार्कजः। एवमुक्तो महावृक्षं लवणः क्रोधमूर्च्छितः शत्रुघ्नो रसि चिक्षेप स च तं शतधाच्छिनत्। तद्दृष्ट्वा विफलं कर्म राक्षसः पुनरेव तु पादपान् सुबहून् गृह्य शत्रुघ्नायासृजद्बली। शत्रुघ्नश्चापि तेजस्वी वृक्षान् आपततो बहून् त्रिभिश्चतुर्भिरेकैकं चिच्छेदनतपर्वभिः। ततो बाणमयं वर्षं व्यसृजद्राक्षसोरसि शत्रुघ्नो वीर्यसम्पन्नः विव्यधेन स राक्षसः। ततः प्रहस्य लवणः वृक्षम् उद्यम्य वीर्यवान् शिरस्यभ्यहनच्छूरं स्रस्ताङ्गः समुमोह वै। तस्मिन् निपतिते वीरे हाहाकारो महान् अभूत् ऋषीणां देवसङ्घानां गन्धर्वाप्सरसां तथा। तमवज्ञायतु हतं शत्रुघ्नं भुवि पातितं रक्षो लब्धान्तरमपि न विवेश स्वमालयम्। नापि शूलं प्रजग्राह तं दृष्ट्वा भुवि पातितं ततो हत इति ज्ञात्वा तान् भक्षान् समुदावहत्। मुहूर्तात् लब्धसंज्ञस्तु पुनस्तस्थौ धृतायुधः शत्रुघ्नो वै पुरद्वारि
ऋषिभिः सम्प्रपूजितः। ततो दिव्यम् अमोघं तं जग्राह शरमुत्तमं ज्वलन्तं तेजसा घोरं पूरयन्तं दिशो दश। वज्राननं वज्रवेगं मेरुमन्दरसन्निभं नतं पर्वसु सर्वेषु संयुगेष्वपराजितम्। अश्रुक्चन्दनदिग्धाङ्गं चारुपत्रं पतत्रिणं दानवेन्द्राचलेन्द्राणाम् असुराणां च दारणम्। तं दीप्तमिव कालाग्निं युगान्ते समुपस्थिते दृष्ट्वा सर्वाणि भूतानि परित्रासम् उपागमन्। स देवासुरगन्धर्वं मुनिभिः साप्सरोगणं जगद्धि सर्वमस्वस्थं पितामहमुपस्थितम्। उवाच देवदेवेशं वरदं प्रपितामहं कच्चिल्लोकक्षयो देव सम्प्राप्तो वायुगक्षयः। नेदृशं दृष्टपूर्वं च न श्रुतं प्रपितामह देवानां भयसम्मोहः लोकानां संक्षयं प्रति। तेषां तद्वचनं श्रुत्वा ब्रह्मा लोकपितामहः भयकारणमाचष्ट लोकानाम् अभयङ्करः। उवाच मधुरां वाणीं शृणुध्वं सर्वदेवताः वधाय लवणस्याजौ शरः शत्रुघ्नधारितः तेजसा तस्य सम्मूढाः सर्वे स्म सुरसत्तमाः। एष पूर्वस्य देवस्य लोककर्तुः सनातनः शरस्तेजोमयो वत्साः येन वै भयमागतम्। एष वै कैटभस्यार्थे मधुनश्च महाशरः सृष्टो महात्मना तेन वधार्थे दैत्ययोस्तयोः। एक एव प्रजानाति विष्णुस्तेजोमयं शरम् एषा एव तनुः पूर्वा विष्णोस्तस्य महात्मनः। इतो गच्छत पश्यध्वं वध्यमानं महात्मना रामानुजेन वीरेण लवणं राक्षसोत्तमम्। तस्य ते देवदेवस्य निशम्य वचनं सुराः आजग्मुर्यत्र युध्येते शत्रुघ्नलवणाबुभौ। तं शरं दिव्यसङ्काशं शत्रुघ्नकरधारितं ददृशुः सर्वभूतानि युगान्ताग्निमिवोत्थितम्। आकाशम् आवृतं दृष्ट्वा देवैः रघुनन्दनः सिंहनादं भृशं कृत्वा ददर्श लवणं पुनः। आहूतश्च पुनस्तेन शत्रुघ्नेन महात्मना
लवणः क्रोधसंयुक्तः युद्धाय समुपस्थितः। आकर्णात् स निकृष्याथ तद्धनुर्धन्विनां वरः तं मुमोच महाबाणं लवणस्य महोरसी। उरस्तस्य विदार्याशु प्रविवेश रसातलं गत्वा रसातलं दिव्यः शरो विबुधपूजितः पुनरेवागमत् तूर्णम् इक्ष्वाकुकुलनन्दनम्। शत्रुघ्नशरनिर्भिन्नः लवणः स निशाचरः पपात सहसा भूमौ वज्राहत इवाचलः। तच्च शूलं महत् तेन हते लवणराक्षसे पश्यतां सर्वदेवानां रुद्रस्य वशमन्वगात्। एकेषु पातेन भृशं निपात्य लोकत्रयस्यापि रघुप्रवीरः विनिर्बभावुत्तमचापबाणः तमः प्रणुद्येव सहस्ररश्मिः। ततो हि देवा ऋषिपन्नगाश्च प्रपूजिरे ह्यप्सरसश्च सर्वाः दिष्ट्या जयो दाशरथेरवाप्तः त्यक्त्वा भयं सर्प इव प्रशान्तः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 69तमः सर्गः।